षट्त्रिंशोऽध्यायः अगस्त्य उवाच श्रीकामकोष्ठपीठस्था महात्रिपुरसुन्दरी कङ्कं विलासमकरोत् कामाक्षीत्यभिविश्रुता श्रीकामाक्षीति सा देवी महात्रिपुरसुन्दरी भूमण्डलस्थिता देवी किं करोति महेश्वरी एतस्याश्चरितं दिव्यं वद मे वदताङ्वरा हयग्रीव उवाच अत्र स्थितापि सर्वेषां हृदयस्था घटोद्भवा तत्तत्कर्मानुरूपं सा प्रदत्ते देहिनां फलम् यत्किञ्चिद्वर्तते लोके सर्वमस्या विचेष्टितं किञ्चिच्चिन्तयते कश्चित् स्वच्छन्दं विदधात्यसौ तस्या एवावतारास्तु त्रिपुराद्याश्च शक्तयः इयमेव महालक्ष्मी ससर्जाण्डत्रयं पुरा परत्रयानामावासं शक्तीनां तिसृणामपि एकस्मादण्डतो जाता अम्बिका पुरुषोत्तमौ श्रीविरिञ्चौ ततोऽन्यस्माद् अन्यस्माच्च गिरा शिवौ इन्दिरां योजयामास मुकुन्देन महेश्वरी पार्वत्या परमेशानं सरस्वत्या पितामहम् ब्रह्माणं सर्वलोकानां सृष्टिकार्ये न्ययुङ्क्तसा वासुदेवं परित्राणे संहारे च त्रिलोचनं ते सर्वेऽपि महालक्ष्मीं ध्यायन्तः शर्मदां सदा ब्रह्मलोके च वैकुण्ठे कैलासे च वसन्त्यमीं कदाचित् पार्वतीदेवी कैलासशिखरे शुभे विहरन्ति महेशस्य पिधानं नेत्रयोर्व्यधात् चन्द्रसूर्यं यतस्तस्य नेत्रात् तस्माज्जगत्त्रयम् अन्धकारावृतमभूद् अतेजस्कं समन्ततः ततश्च सकलालोकास्त्यक्तदेव पितृक्रियाः इति कर्तव्यता मूढा न प्रजानन्त किञ्चन तद्दृष्ट्वा भगवान् रुद्रः पार्वतीमिदमब्रवीत् त्वया पापं कृतं देवि मम नेत्रपिधानतः ऋषयस्त्यक्ततपसो हतसन्ध्याश्च वैदिकाः सर्वं च वैदिकं कर्म त्वया नाशितमम्बिके तस्मात् पापस्य शान्त्यर्थं तपः कुरु सुदुष्करं गत्वा काशीं व्रतं तत्र किञ्चित्कालं समाचर पश्चात् काञ्चीपुरं गत्वा कामाक्षीं तत्र द्रक्ष्यसि आराधयैतां नित्यां त्वं सर्वपापहरीं शिवां तुलसीमग्रतः कृत्वा कम्पाकूले तपः कुरु इत्यादिश्य महादेवस्तत्रैवान्तरधीयतां तथा कृतवती शानी भर्तुराज्ञानुवर्तिनी चिरेण तपसा क्लिष्टाम् अनन्यहृदयां शिवाम् अग्रतः कृतसान्निध्या कामाक्षी वाक्यमब्रवीत् वत्से तपोभिरत्युग्रैरलं प्रीतास्मि सुव्रते उन्मील्य नयने पश्चात् पार्वती स्वपुरस्थितां बालार्कायुतसङ्काशां सर्वाभरणभूषितां किरीटहारकेयूर कटकाद्यैरलङ्कृतां पाशाङ्कुशेक्षुकोदण्ड पञ्चबाणलसत्करां किरीटमुकुटोल्लासि चन्द्ररेखाविभूषणां विधातृहरिरुद्रेश सदाशिवपदप्रदां सगुणं ब्रह्मतामाहुर् अनुत्तरपदाभिधां
प्रपंचद्वय निर्माण कारिणीं तां पराम्बिकां तां दृष्ट्वाथ महाराज्ञीं महानंद परिप्लुता पुलकाचित सर्वांगी हर्षेणोत्फुल्ललोचना चंडिका मंगलादेश्च सहसा स्वसखी जनैः प्रणिपत्य च साष्टांगं कृत्वा चैव प्रदक्षिणां बद्धांजलिपुटा भूय प्रणतास्वैक्यरूपिणी तामाह कृपया वीक्ष्य महात्रिपुरसुंदरी बाहुभ्यां संपरिष्वज्य सस्नेहमिदमब्रवीत् वत्से लभस्वभर्तारं रुद्रं स्वमनसेप्सितं लोके त्वमपि रक्षार्थं ममाज्ञामनुवर्तय अहं त्वमिति को भेदस्त्वमेवाहं न संशयः किं पापं तव कल्याणी त्वं हि पापनिकृन्तने आमनन्ति हि योगीन्द्रास्त्वामेव ब्रह्मरूपिणीं लीलामात्रमिदं वत्से परलोकविडम्बनम् इत्यूचिषीं महाराज्ञीं अम्बिकां सर्वमंगला भक्त्या प्रणम्य पश्यन्ती परां प्रीतिमुपाययौ स्तुवत्यामेव पार्वत्यां तदानीमेव सा परा प्रविष्टा हृदयं तस्याः प्रहृष्टाया महामुने अथ विस्मयमापन्ना चिन्तयन्ती मुहुर्मुहुः स्वप्नः किमेष दृष्टो वा माया किमथवा भ्रमः इत्थं विमृश्य परितः प्रेरयामास लोचने जयां च विजयां पश्चात् सख्यावलोक्य सस्मिते प्रसन्नवदना सा तु प्रणते वदति स्म सा एतावन्तमलङ्कालं कुत्र याते युवां प्रिये मया दृष्टां तु कामाक्षीं युवां चेत् किमपश्यतं सख्यौ तु तद्वचः श्रुत्वा प्रहर्षोत्फुल्ललोचने पुष्पाणि पूजनार्हाणि निधायाग्रे समूचतुः सत्यमेवाधुना दृष्टा ह्यावाभ्यामपि सा परा न स्वप्नो न भ्रमो वापि साक्षात् ते हृदयं गता इत्युक्त्वा पार्श्वयोस्तस्य निषण्णे विनयानते एकाम्रमूले भगवान् भवानी विरहार्तिमान् गौरी सम्प्राप्तये दध्यौ कामाक्षीं नियतेन्द्रियः तत्रापि कृतसान्निध्या श्रीविद्यादेवता परा आचष्ट कृपया तुष्टा ध्यायन्तं निश्चलं शिवम् अलं ध्यानेन कन्दर्प दर्पघ्नत्वं ममाज्ञया अङ्गीकुरुष्व कन्दर्पं भूयो मच्छासने स्थितम् एकाम्रसंज्ञे मत्पीठे त्रिहैव निवसन् सदा त्वमेवागत्य मत्प्रीत्यै सन्निधौ मम सुव्रत गौरीमनुगृहाणत्वं कम्पानीरनिवासिनीं तापद्वयं जहीह्याशु योगजं तद्वियोगजम् इत्युक्त्वान्तर्दधे तस्य हृदये परमारमा शिवो व्युत्थाय सहसा धीरः संहृष्टमानसः तस्या अनुग्रहं लब्ध्वा सर्वदेव निषेवितः हृदि ध्यायंश्च तामेव महात्रिपुरसुन्दरीं यद्विलासात् समुत्पन्नं लयं याति च यत्र वै जगच्चराचरं चैतत् प्रपञ्चद्वितयात्मकं भूषयन्तीं शिवां कम्पाम् अनुकम्पार्द्रमानसाम् अङ्गीकृत्य तदा गौरी वैवाहिकविधानतः आदाय वृषमारुह्य कैलासशिखरं ययौ
पुनरन्यं महाप्राज्ञं समाकर्णय कुम्भज आदिलक्ष्म्याः प्रभावं तु कथयामि तवानघ। सभायां ब्रह्मणो गत्वा समासे दुस्त्रिमूर्तयः दिक्पालाश्च सुराः सर्वे सनकाद्यश्च योगिनः। देवर्षयो नारदाद्या वसिष्ठाद्याश्च तापसाः ते सर्वे सहितास्तत्र ब्रह्मणश्च कपर्दिनः। द्वयोः पञ्चमुखत्वेन भेदं न विविदुस्तदा अन्योन्यं पृष्टवन्तस्ते ब्रह्मा कः कश्च शङ्करः। तेषां संवदतां मध्ये क्षिप्रमन्तर्हितः शिवः। तदा पञ्चमुखो ब्रह्मा सितो नारायणस्तयोः उभयोरपि संवादस्त्वहं ब्रह्मेत्यजायत। अज्ञमन्नाभिकमलाज्जातस्त्वं यन्ममात्मजः। सृष्टिकर्ता त्वहं ब्रह्मा नाम साधर्म्यतस्तथा। त्वं च रुद्रश्च मे पुत्रौ सृष्टिकर्तुरुभौ युवाम्। इति मायामोहितयोरुभयोरन्तरे तदा तयोश्च स्वस्य माहात्म्यम् अहं ब्रह्मेति दर्शयन् प्रादुरासीन्महाज्योतिस्तम्भरूपो महेश्वरः। ज्ञात्वैवैनं महेशानं विष्णुस्तूष्णीं ततस्थितः पञ्चवक्त्रस्ततो ब्रह्मा ह्यवमत्यैवमास्थितः। ब्रह्मणः शिरसामूर्ध्वं ज्योतिश्चक्रमभूत्पुरः तन्मध्ये संस्थितो देवः प्रादुरासो मया सह। ऊर्ध्वमैक्षथ भूयस्तम् अवमत्यवचोऽब्रवीत् तन्निशम्य भृशं क्रोधम् अवापत्रिपुरान्तकः। विष्णुमेवं तदालोक्य क्रोधेनैव विकारतः। तयोरेव समुत्पन्नो भैरवः क्रोधसंयुतः। मूर्धानमेकं चिच्छेद नखेनैव तदा विधेः। आहेति तत्र सर्वेऽपि क्रन्दन्तश्च पलायिताः। अथ ब्रह्मकपालं तु नखलग्नं स भैरवः। भूयो भूयो धुनोति स्म तथापि न मुमोचतम्। तद्ब्रह्महत्यामुक्त्यर्थं चचारधरणीतले पुण्यक्षेत्राणि सर्वाणि गङ्गाद्याश्च महानदीः। न च ताभिर्विमुक्तोऽभूत् कपाली ब्रह्महत्यया। विषण्णवदनो दीनो निःश्रीकैव लक्षितः। चिरेण प्राप्तवान् काञ्चीं ब्रह्मणा पूर्वमोषिताम्। तत्र भिक्षामटन् नित्यं सेवमानः परां श्रियं पञ्चतीर्थे प्रतिदिनं स्नात्वा भूलक्षणाङ्किते। कञ्चित्कालमुवासाथ प्रभ्रान्त इव बिल्वलः काञ्चीक्षेत्रनिवासेन क्रमेण प्रयताशयः। निर्धूतनिखिलातङ्कः श्रीदेवीं मनसा वहन् उत्तरे सेवितुं लक्ष्म्या वासुदेवेन दक्षिणे। श्रीकामकोष्ठमागत्य पुरस्तात् तस्य संस्थितः। आदिलक्ष्मीपदध्यानम् आतता नयतात्मवान्। यथा दीपो निवातस्थो निस्तरङ्गो यथाम्बुधिः तथान्तर्वायुरोधेन न च चालाचलेश्वरः। तैलधारावदच्छिन्नाम् अनवच्छिन्नभैरवः वितेने शैलतनया नाथश्रीध्यानसन्ततिं। न ब्रह्मा नैव विष्णुर्वा न सिद्धः कपिलोऽपि वा नान्ये च सनकाद्याये मुनयो वा शुकादयः। तया समाधिनिष्ठायां न समर्थाः कथञ्चन।
अथ श्रीभावयोगेन श्रीभावं प्राप्तवान् शिवः ततः प्रसन्ना श्रीदेवी प्रभामण्डलवर्तिनी अर्धरात्रे पुरस्थित्वा वाचं प्रोवाच वाङ्मयी श्रीकण्ठ सर्वपापघ्ना किं पापं तव विद्यते मद्रूपस्त्वं कथं देहः सेयं लोकविडम्बना श्वो भूते ब्रह्महत्यायाः क्षणान्मुक्तो भविष्यसि इत्युक्त्वान्तर्दधे तत्र महासिंहासनेश्वरी भैरवोऽपि प्रहृष्टात्मा कृतार्थश्रीविलोकनात् विनीयतं निशाशेषं श्रीध्यानैकपरायणः प्रातः पञ्चमहातीर्थे स्नात्वा सन्ध्यामुपास्य च पुनः पुनर्धूनुते स्म करलग्नं कपालकम् तथापि तत्तु नाश्रंसत् सनिर्वेदं परङ्गतः स्वप्नः किमेष माया वा मानसभ्रान्तिरेव वा मुहुरेवं विचिन्त्येष शोकव्याकुलमानसः स्वयमेव निगृह्याथ शोकं धीराग्रणीः शिवः तुलसीमण्डलं नत्वा पूजयित्वा पुरस्थितः निगृहीतेन्द्रियग्रामः समाधिस्थोऽभवत्पुनः याममात्रे गते देवी पुनः सान्निध्यमागता अलं समाधिना शम्भो निमज्जात्र सरोवरे इत्यादिश्यति रोधत्त सोऽपि चिन्तामुपागमत् इयं च माया स्वप्नो वा किं कर्तव्यं मयाथ वा श्वो भूते ब्रह्महत्यायाः क्षणान्मुक्तो भविष्यसि इत्युक्तं श्रीपरादेव्या यामातीतमिदं दिनम् एवं सर्वं च मिथ्यैवेत्यधिकं चिन्तयावृतः भगवान् व्योमवाण्या तु निमज्जाप्स्विति गर्जितम् श्रुत्वा शङ्कां समुत्सृज्य तत्त्वं निश्चित्य शङ्करः निममज्जसरस्यां तु गङ्गायां पुनरुत्थितः तत्र काशीं समालोक्य किमेतदिति चिन्तयन् समुहूर्तं स्थितस्तूष्णीं नखलीनकपालकः ललाटन्तपमुद्वीक्ष्य तरणीं तरुणोन्दुभृत् भिक्षार्थं नगरीमेनां प्रविवेशवशी शिवः गृहाणि कानिचिद्गत्वा प्रतोल्यां पर्यटन् भवः सोपश्यदग्रतः काञ्चित् काञ्चीं श्रीदेवताकृतिं भिक्षां ज्योतिर्मयीं तस्मै दत्त्वा क्षिप्रं तिरोदधे क्षणाद् ब्रह्मकपालं तत् प्रच्युतं तन्नखाग्रतः तद्दृष्ट्वाद्भुतमीशानः कामाक्षी शीलमुत्तमं प्रसन्नवदनाम्भोजो बहुमेने मुहुः परम् पुरी काञ्ची पुरी पुण्या नदी कम्पा नदी परा देवता सैव कामाक्षीत्यासीत् सम्भावना पुरः इत्थं देवी प्रभावेण विमुक्तः सङ्कटाद्धरः स्वस्थः स्वस्थानमगमच्छ्लाघमानः परां श्रियं पुनरन्यत् प्रवक्ष्यामि विलासं शृणु कुम्भज प्रभावं श्रीमहादेव्याः कामदं शृण्वतां सदा अयोध्याधिपतिश्रीमान् नाम्ना दशरथो नृपः सन्तानरहितो तिष्ठद् बहुकालं शुचाकुलः रहस्यासूयमतिमान् वसिष्ठं स्वपुरोहितम् उवाचाचारसंशुद्धः सर्वशास्त्रार्थवेदिनं श्रीनाथ बहवोऽतीताः कालानाधिगतः सुतः सन्ततेर्मम सन्तापः
संततं वर्धते तरां किं कुर्वे यदि संतान संपत्स्यात्तन्निवेदया। वसिष्ठ उवाच मनुवंश महाराज रहस्यं कथयामि ते अयोध्या मथुरा माया काशी कांची ह्यवंतिका एता पुण्यतमाः प्रोक्ताः पुरीनामुत्तमोत्तमाः अस्याः सान्निध्यमात्रेण महात्रिपुरसुन्दरीम् अर्चयन्ति ह्ययोध्यायां मनुष्या अधिदेवताम् नैतस्याः सदृशी काचिद् देवता विद्यते परा एनामेवार्चयन्त्यन्ये सर्वे श्रीदेवतां नृपा ब्रह्मविष्णुमहेशाद्याः सस्त्रीकाः सर्वदा सदा नारिकेलफलालीभिः पनसैः कदलीफलैः मध्वाज्यशर्कराप्राज्यैर्महापायसराशिभिः सिद्धद्रव्यविशेषैश्च पूजयेत् त्रिपुराम्बिकाम् अभीष्टमचिरेणैव सम्प्रदास्यति सैव नः। इत्युक्तवन्तमभ्यर्च्य गुरुमिष्टैरुपायनैः स्वाङ्गजप्राप्तये भूयो विससर्जविशां पतिः। ततो गुरूक्तरीत्यैव ललितां परमेश्वरीम् अर्चयामास राजेन्द्रो भक्त्या परमयायुतः। एवं प्रतिदिनं पूजां विधाय प्रीतमानसः अयोध्यां देवता धामाम् अशिषत् तत्र सङ्गतः। अर्धरात्रे व्यतीते तु निभृतोल्लासदीपिके किञ्चिन्निद्रालसस्यास्य पुरतस्त्रिपुराम्बिका पाशाङ्कुशधनुर्बाणा परिष्कृतचतुर्भुजा सर्वशृङ्गारवेषाढ्या सर्वाभरणभूषिता स्थित्वा वाचमुवाचे मां मन्दमिन्दुमतीसुतम्। अस्ति पङ्क्तिरथश्रीमन् पुत्रभाग्यं तवानघ विश्वासघातकर्माणि सन्ति पूर्वकृतानि ते। तादृशां कर्मणां शान्त्यै गत्वा काञ्चीपुरं वरं स्नात्वा कम्पासरस्यां च तत्र मां पश्य पावनीं। मध्ये काञ्चीपुरस्य त्वं कन्दराकाशमध्यगं कामकोष्ठं विपाप्मापि सप्तद्वारबिलान्वितं साम्राज्यसूचकं पुंसां त्रयाणामपि सिद्धिदम्। प्राङ्मुखी तत्र वर्तेऽहं महासिंहासनेश्वरी महालक्ष्मीस्वरूपेण द्विभुजा पद्मधारिणी चक्रेश्वरी महाराज्ञी ह्यदृश्या स्थूलचक्षुषां ममाक्षिजा महागौरी वर्तते मम दक्षिणे सौन्दर्यसारसीमा सा सर्वाभरणभूषिता। मया च कल्पिता वासा द्विभुजा पद्मधारिणी महालक्ष्मीस्वरूपेण किं वा कृत्यात्मना स्थिता। आपीठमौलिपर्यन्तं पश्यतस्तां ममांशजां पातकान्याशु नश्यन्ति किं पुनस्तूपपातकम्। कुवासना कुबुद्धिश्च कुतर्कनिचयश्च यः कुदेहश्च कुभावश्च नास्तिकत्वं लयं व्रजेत्। कुरुष्व मे महापूजां सितामध्वाज्यपायसैः विविधैर्भक्ष्यभोजैश्च पदार्थैः षड्रसान्वितैः। तत्रैव सुप्रसन्नाहं पूरयिष्यामि ते वरम् उपदिश्येति सङ्ग्राज्ञी दिव्यमूर्तिस्थिरो दधे। राजापि सहसोत्थाय किमेतदिति विस्मितः देवीमुद्बोध्य कौसल्यां शुभलक्षणलक्षिताम्।
तस्यैतद्रात्रिवृत्तान्तं कथयामास सादरं तत्समाकर्ण्य सा देवी सन्तोषमभजत् तदा प्राप्तहर्षो नृपः प्रातस्तया दयितया सह अनेकसचिवोपेतः काञ्चीपुरमुपागमत् स्नात्वा कम्पातरङ्गिण्यां दृष्ट्वा देवीं च पावनीं पञ्चतीर्थे ततः स्नात्वा देव्या कौसल्यया नृपः गोभूवस्त्रहिरण्याद्यैस्तत्तीर्थक्षेत्रवासिनः प्रीणयित्वा सपत्नीकस्तथा तद्भक्तिपूजकान् अथालयं समाविश्य महाभक्त्या नृपोत्तमः प्रदक्षिणत्रयं कृत्वा विनयेन समन्वितः ततः सन्निधिमागत्य देव्या कौसल्यया सह श्रीकामकोष्ठनिलयं महात्रिपुरसुन्दरीं त्रिमूर्तिजननीमम्बां दृष्ट्वा श्रीचक्ररूपिणीं प्रणिपत्य तु साष्टाङ्गं भार्यया सह भक्तिमान् स्वपुरे त्रैपुरे धाम्नि पुरेक्ष्वाकुप्रवर्तिते दुर्वाससा सशिष्येण पूजार्थं पूर्वकल्पिते दासी दासध्वजारोह गृहोत्सवसमन्विते तत्र स्वगुरुणोक्तं च कृत्वा स्वात्मार्घपूजनं रात्रौ स्वप्ने तु यद्रूपं दृष्टवान् स्वपुरे महः तदेवात्रापि सन्दध्यौ सन्निधौ राजसत्तमः चिरं ध्यात्वा महाराज सुवासांसि बहूनि च दिव्यान्यायतनान्यस्यै दत्त्वा स्तोत्रं चकारः पादाग्रलम्बि परमाभरणाभिरामे मञ्जीररत्नरुचिमञ्जुलपादपद्मे पीताम्बरस्फुरितपेशलहेमकाञ्चि केयूरकङ्कणपरिष्कृतबाहुवल्ली पुण्ड्रेक्षुचापविलसन् मृदुवामपाणे रत्नोर्मिकासुमशराञ्चितदक्षहस्ते वक्षोजमण्डलविलासिवलक्षहारि पाशाङ्कुशाङ्गदलसद्भुजशोभिताङ्गी वक्त्रश्रिया विजितशारदचन्द्रबिम्बे ताटङ्करत्नकरमण्डितगण्डभागे वामेकरे सरसिजं सुविसङ्दधाने कारुण्यनिर्झरदपाङ्गयुते महेशी माणिक्यसूत्रमणिभासुरकम्बुकण्ठि भालस्थचन्द्रशकलोज्ज्वलितालकाढे मन्दस्मितस्फुरणशालिनि मञ्जुनासे नेत्रश्रिया विजितनीलसरोजपत्रे सुभ्रूलते सुवदने सुललाटचित्रे योगीन्द्रमानससरोजनिवासहंसी रत्नानुबद्धतपनीयमहाकिरीटे सर्वाङ्गसुन्दरि समस्तसुरेन्द्रवन्द्ये काङ्क्षानुरूपवरदे करुणार्द्रचित्ते साम्राज्यसम्पदभिमानिनि चक्रनाथे इन्द्रादिदेवपरिषेवितपादपद्मे सिंहासनेश्वरि परे मयि सन्निदध्याः इति स्तुत्वा स भूपालो बहिर्निर्गत्य भक्तितः तस्यास्तु दक्षिणे भागे महागौरीं ददर्शः प्रणम्य दण्डवद्भूमौ कृत्वा चास्याः स्तुतिं पुनः दत्त्वा चास्यै महार्हाणि वासांसि विविधानि च अमूल्याणि महार्हाणि भूषणानि महान्ति च ततः प्रदक्षिणीकृत्य निर्गत्य सह भार्यया स्वगुरूक्तविधानेन महापूजां विधाय च
तामेव चिन्तयंस्तत्र सप्तरात्रमुवाससः अष्टमे दिवसे देवीं नत्वा भक्त्या विलोकयन् अम्बाभीष्टं प्रदेहीति प्रार्थयामास चेतसा सुप्रसन्ना च कामाक्षी सान्तरिक्षगिरावदत् भविष्यन्ति मदंशास्ते चत्वारस्तनया नृपा इत्युदीरितमाकर्ण्य प्रमोदविकसन्मुखः श्रियं प्रणम्य साष्टाङ्गम् अनन्यशरणः पराम् आमन्त्र्य मनसैवाम्बां सस्त्रीकः सह मन्त्रिभिः अयोध्यां नगरीं प्रापद् इन्दुमत्यास्तु नन्दनः एवं प्रभावा कामाक्षी सर्वलोकहितैषिणी सर्वेषामपि भक्तानां काङ्क्षितं पूरयत्यलम् एनां लोकेषु बहवः कामाक्षीं परदेवताम् उपास्य विधिवद्भक्त्या प्राप्ताः कामा न शेषतः अद्यापि प्राप्नुवन्त्येव भक्तिमन्तः फलं मुने अनेके च भविष्यन्ति कामाक्ष्याः करुणादृशः माहात्म्यमस्याः श्रीदेव्याः को वा वर्णयितुं क्षमः नाहं न शम्भुर्न ब्रह्मा न विष्णुः किमुतापरे इति ते कथितं किञ्चित् कामाक्ष्याः शीलमुज्ज्वलम् शृण्वतां पठतां चापि सर्वपापहरं स्मृतम् इति श्रीब्रह्माण्डमहापुराणे उत्तरभागे हयग्रीवागस्त्यसंवादे ललितोपाख्याने कामाक्षी प्रभावकथनं नाम षत्त्रिंशोऽध्यायः।